हंसाय ध्वंसायामित द्धुं तेजसे हंसवाहनरूपाय भास्कराय नमो नमः वेदाङ्गाय पतङ्गाय विहङ्गारुढगामिने हरिद्वर्णतुरङ्गाय भास्कराय नमो नमः भुवनत्रयदीप्ताय भुक्तिमुक्तिप्रदाय च भक्तधारित्रयनाशाय भास्करायणमो नमः लोकालोकप्रकाशाय सर्वलोकैकचक्षुषे लोकोत्तरचरित्राय भास्कराय नमो नमः सप्तलोकप्रकाशाय सप्तसप्तिरथाय च सप्तद्वीपप्रकाशाय भास्कराय नमो नमः मार्ताण्डाय ध्युम्नये भानवे चित्रभानवे प्रभाकराय मित्राय भास्कराय नमो नमः नमस्ते कमलानाथ नमस्ते कमलप्रिय नमः कमलहस्ताय भास्कराय नमो नमः नमस्ते ब्रह्मरूपाय नमस्ते विष्णुरूपिणे नमस्ते रुद्ररूपाय भास्कराय नमो नमः सत्यज्ञानस्वरूपाय सहस्रकिरणाय च गीर्वाणभीतिनाशाय भास्कराय नमो नमः सर्वदुःखोपशान्ताय सर्वपापहराय च सर्वव्याधि विनाशाय भास्कराय नमो नमः सहस्रपत्र नेत्राय सहस्राक्षस्तुताय भास्कराय नो नमः नित्याय निरवध्याय निर्मलज्ञानमूर्थाय निगमाथप्रकाशाय भास्कराय नमो नमः आधिमध्यान्तशून्याय वे वेदान्तवेदिने नादबिन्दुस्वरूपाय भास्कराय नमो नमः निर्मलज्ञानरूपाय रम्यतेजस्वरूपिणे ब्रह्म भास्कराय नमो नमः नित्यज्ञानाय नित्याय निर्मलज्ञानमोतये निगमार्थस्वरूपाय भास्कराय नमो नमः कुष्ठव्याधिविनाशाय दुष्टव्याधीहराय च इष्ठातदायिने तस्मै भास्कराय नमो नमः भवरोगैकवैद्याय सर्वरोगापहारिणे एकनेत्रस्वरूपाय भास्कराय नमो नमः धारित्रयदोषनाशाय घोरपापहराय च दुष्टशिक्षणधुर्याय भास्कराय नमो नमः होमानुष्ठानरूपेण कालमृत्युहराय च किरण्यवर्णदेहाय भास्कराय नमो नमः सर्वसंवत्प्रधात्रे च सर्वदुःखविनाशने सर्वोपद्रवनाशाय भास्कराय नमो नमः नमो धर्मनिधानाय नमः सुकृदसाक्षिणे नमः प्रत्यक्षरूपाय भास्कराय नमो नमः सर्वलोकैकपूर्णाय कालकर्मघहारिणे नमः पुण्यस्वरूपाय भास्कराय नमो नमः द्वन्द्व्याधिविनाशाय सर्वदुःखविनाशिने नमस्तापत्रयज्ञाय भास्कराय नमो नमः कालरूपाय कल्याण मूर्तये कारणाय च अविद्याभयसंहर्त्रे भास्कराय नमो नमः